इंद्ररुद्रमरुतघ स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः देवाय तस्मै नमः। ओम श्री कृष्ण परब्रह्मणे नमः। गीता चतुर्दशोऽध्यायः गुणत्रयविभागः योगः। भगवानुवाच प्रवक्ष्यामि ज्ञानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि विजायन्ते तदेन मम योगे महद्ब्रह्मा तस्मिन् गर्भं दधाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदपिताः सत्त्वं रजस्तमैति गुणाप्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनाम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सत्ये सञ्जयति रजस्कर्मणि भारत ज्ञानमावृत्य तु प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्त्वं स्ताति भारत रजो सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु तेऽस्मिन् प्रकाशमुपजायते ज्ञानं यदा तदा विद्यात् विवृतं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा तानि जायन्ते अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते तरुते कुर्वन्तः यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् लोकान् अमलान् प्रतिपद्यते गत्वा सर्वसङ्गेषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुखस्याहो सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवत्वज्ञानभेदः ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्थाः गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारम् पश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतान् नतीत्यत्रीन् देहसमुद्भवान् जरा व्याधि विमुक्तोऽमृतमश्नुते उवाच स्त्रीन् गुणानेता
गुणान् अतीतो भवति प्रभो चारः कथं कोत्वा त्रीन् गुणान् अतिवर्तते भगवानुवाच च प्रवृत्तिं च मोहमेव च पाण्डव प्रवृत्तानि न निवृत्तानि कर्षति नवदासीनं यते देश समलोष्टाश्मकाञ्चनः धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतसमुच्यते मां च यो विचारेण भक्तियोगेन सेवते सर्वान् समतीतेयान् ब्रह्मभूयाय कल्पते ब्रह्मणो युक्तनिष्ठाहम् अमृतस्य वयस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः।